विशुद्धौ ते शुद्ध विशुद्धौ ते शुद्ध विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् स्फटिकविशदं व्योमजनकम् स्फटिकविशदं व्योमजनकम् विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवं सेवे देवीमपि शिवं सेवे देवीमपि शिवसमानव्यवसिताम् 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 शिवं सेवे देवीमपि शिवसमानव्यवसिताम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्या ययोः कान्त्या यान्त्या ययोः कान्त्या यान्त्या शिशिकिरणसारूप्यसरणे शशिकिरणसारूप्यसरणेः शशिकिरणसारूप्यसरणेः ययोः कान्त्या यान्त्या शिशिकिरणसारूप्यसरणे ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेः ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता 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 विलसति चिकोरीव जगति विलसति चकोरीव जगति विलसति चकोरीव जगति विधूतान्तर्ध्वान्ता विलसति चिकोरीव जगति विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विशुद्धौ ते शुद्धस्फटिकविशतं व्योमजनकम् विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्या शिशिकिरणसारूप्यसरणेः ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेः ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति चिकोरीव जगति विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति चिकोरीव जगति ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम्
ययोः कान्त्या यान्त्यास्यसि किरणसारूप्यसरणेः विधूतां तद्ध्वान्ता विलसति चकोरीव जगति विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्यास्यसि किरणसारूप्यसरणेः विधूतां तर्ध्वान्ता विलसति चकोरीव जगति।